च्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे च्युतं केशवं सत्यभा माधवं माधवं श्रीधरं राधिकाराधितं किन्दिरामन्दिरं चेतसा सुन्दरदेवकीनन्दनं नन्दजं सन्ददे जिष्णवे चक्रिने रुक्मिनी रागिने जानकी जानये वल्लभी वल्लभा याचितायात्मनि कंसविध्वंसिने वंसिने ते नमः देवासुदेवाजिता श्रीनिधे अच्युतानन्त हे माधवा द्वारकानायका द्वारका नायका द्रौपदी रक्षका राक्षस शोभितः सीतया शोभितो दण्डकारण्यभूपुण्यताकारणं लक्ष्मणेनान्वितो वानरै सेवितो गस्त्यसम्पूजितो राघव पातु ष्टकृद्वेषिण केसि हाकं सहृद्वंसिकावादकः पूतना कोपकः सूरजा खेलनु बालगोपालकः पातु मां सर्वदा योद्धवत् प्रस्फुरद्वाससं प्रावृढं बोधवत् प्रोलसद्विग्रहम् वन्यया मालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे तैः कुन्तलैर्भाजमानाननम् रत्नमौळिं लसत्कुण्डलं गण्डयो हारतेयूरतं कङ्कणप्रोज्वालं किङ्किणीमञ्जुलं श्यामलं तं भजे अच्युतास्याकं यः पटे तिष्ठदं प्रेमतः प्रत्ययं पुरुषम् अच्युतस्याष्टकं यः पटे तिष्ठदं प्रेमतः प्रत्ययं पुरुषसंस्कृहम् सुन्दरं वेद्य तस्य वास्यो हरिर्जायते सत्वरम् अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिम् श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे इति श्रीमत्परमहंसा परिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्य पादशिष्यस्य श्रीमत् शङ्करभगवतः कृतो श्री, श्री, श्री अच्युताष्टकं सम्पो ुतानन्त हे माधवाधोक्षज द्वारकानायकारौ परि रक्षक राक्षसक्षोभितं सीतया शोभितो दण्डकारण्यभूपुण्यताकारणं लक्ष्मण ूतना कोपकसूरजाखेलनो बालगोपालक पातु मां सर्वदा विद्युदुद्योतवत् प्रस्फुरत्वा ससं प्रावृ च्योतस्याष्टगम्य पठे देष्टदं प्रेमत प्रत्यहम्